अथ अष्टमोऽध्यायः। हरिः ॐ। वाजश्च मे प्रसवश्च मे प्रियतिश्च मे प्रशीतिश्च मे दीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे यज्ञेन कल्पन्तां माम्। प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च आधिपत्यं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोतं च मे दक्षश्च मे बलं च मे यज्ञेन कल्पन्तां माम्। ओजश्च मे सहचम् आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे अंगानि च मे स्थेनि च मे परुगुंखी च मे शरीराणि च आयुश्च मे जराश्च मे यज्ञेन कल्पन्तां माम्। ज्येष्ठं च आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे धीमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्षिमा च मे द्राघिमा च मे बुद्धं च मे बुद्धिश्च मे यज्ञेन कल्पन्तां माम्। सत्यं च मे सदा च मे जगच्च मे धनं च मे विश्वं च मे महा च मे क्रीडा च मे मोदं च मे जातं च मे जनिक्ष्यमाणं च मे सूक्तं च मे सुकृतं च मे यज्ञेन कल्पन्तां माम्। ऋतं च मे मृतं च मे यक्ष्मं च मे नामय च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्तं च मे भयं च मे सुखं च मे शयनं च मे सुखा च मे सुदिनं च मे यज्ञेन कल्पन्तां माम्। जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महच्च मे संवी च मे ज्ञातं च मे सोश्च मे प्रसोश्च मे शीरं च मे लयश्च मे यज्ञेन कल्पन्तां माम्। सं च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रवणं च मे बद्धं च मे श्रेयश्च मे वशीयश्च मे यशश्च मे यज्ञेन कल्पन्तां माम्। ऊर्क च मे सुनीता च मे पयश्च मे रसश्च मे घृतं च मे मधुश्च मे शक्ति च मे सपीतिश्च मे किशिश्च मे विशिश्च मे जैतं च औद्भिद्यं च मे यज्ञेन कल्पन्तां माम्। रयश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभो च मे प्रभो च मे पूर्णं च मे पूर्णतरं च मे कोयं च मे शितं च मे नं च मे सुश्च मे यज्ञेन कल्पन्तां माम्। वित्तं च मे वेद्यं च मे भूतं च मे भविक्य च मे सुगं च मे सुपथ्यं च म ऋद्धं च म ऋद्धिश्च मे क्लिप्तश्च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे यज्ञेन कल्पन्तां माम्। बृहयश्च मे जवा च मे मासा च मे तिलाश्च मे मुग्धा च मे खल्वा च मे प्यङ्गवश्च मे णवश्च मे श्यामका च मे निवाराश्च मे गोधूमा च मे मसूराश्च मे यज्ञेन कल्पन्तां माम्। अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकता च मे वनस्पतयश्च मे हिरण्यं च मे यशश्च मे श्यामं च मे लोहं च मे शीशं च मे तपु च मे यज्ञेन कल्पन्तां माम्। आग्नेश्चम आपश्च मे विरुधश्चम औषधयश्च मे कृष्णपत्या च मे कृष्णपत्या च मे ग्राम्या च मे पशु आरण्या च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे यज्ञेन कल्पन्तां माम्। वसु च मे वसति च मे कर्म च मे शक्ति च मे अर्थ च मे हेम च म इत्या च मे गतिश्च मे सुगतिश्च मे यज्ञेन कल्पन्तां माम्। अग्नि च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूखा च म इन्द्रश्च मे बृहस्पति च म इन्द्रश्च मे यज्ञेन कल्पन्तां माम्। मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे
मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे यज्ञेन कल्पन्तां माम्। पृथिवी च मे इन्द्रश्च मे अन्तरिक्ष च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे समा च मे इन्द्रश्च मे नक्षत्राणि च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे यज्ञेन कल्पन्तां माम्। आगुंशुश्च मे रश्मि च मे ताभ्य च मे धीपतिश्च म उपागुंशुश्च मे अन्तर्याम च ऐन्द्रवायवश्च मे मैता वरुणश्च मे आसीनश्च मे प्रदीपस्थानश्च मे शुक्रश्च मे मंथी च मे यज्ञेन कल्पन्तां माम्। आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निष्कीवल्यश्च मे सावित्रश्च मे सारथश्च मे पार्वतश्च मे हारियोजनश्च मे यज्ञेन कल्पन्तां माम्। श्रुश्च मे चमसा च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे दिग्वणे च मे पूतभी च आधवनीयश्च मे वीदिश्च मे वर्हिश्च मे बभृथश्च मे सुगाकारश्च मे यज्ञेन कल्पन्तां माम्। अग्नि च मे घर्म च मे अर्क च मे सूर्यश्च मे प्राणश्च मे सोमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे अङ्गुल्यः शक्वरयो दिशश्च मे यज्ञेन कल्पन्तां माम्। व्रतं च मे ऋतवश्च मे तपश्च मे संवत्सर च मे होराति उर्वष्ठीवे बृहद्रथन्तरे च मे यज्ञेन कल्पन्तां माम्। एका च मे तिसश्च मे तिसश्च मे पंच च मे पंच च मे सप्त च मे सप्त च मे नव च मे नवचम एकादश च मे एकादश च मे त्रयोदश च मे त्रयोदश च मे पंचदश च मे पंचदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च मे एकविंशतिश्च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च मे पंचविंशतिश्च मे पंचविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे नवविंशतिश्च मे चम एकत्रिंशच्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे यज्ञेन कल्पन्तां माम्। चतस्र च मे अष्टौ च मे अष्टौ च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विंशतिश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे यज्ञेन कल्पन्तां माम्। त्रयवी च मे त्रयवी च मे तित्यवाटश्च मे तित्यौही च मे पंचावी च मे पंचावी च मे त्रिवत्सा च मे त्रिवत्सा च मे त्रिज्यवाटश्च मे त्रिजौही च मे यज्ञेन कल्पन्तां माम्। पष्टवाट च मे पष्टौही च उक्षा च मे वशा च मे उक्षा च मे वशा च मे ऋखवश्च मे वेह च मे नड्वा च मे धेनुश्च मे यज्ञेन कल्पन्तां माम्। बाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा कृतवे स्वाहा बसवे स्वाहा हरपतये स्वाहा इनमुग्धाय स्वाहा मुग्धाय वैनगुंशिनाय स्वाहा विनगुंशिन आन्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहा अधिपतये स्वाहा प्रजापतये स्वाहा यन्तेरान्मित्याय जन्तासीजमन ऊर्जित्वा वृष्टित्वा प्रजानां त्वाधिपत्याय आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोतं यज्ञेन कल्पतां वाग्यज्ञेन कल्पतां मनोयज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां ब्रह्मा यज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पतां स्वरयज्ञेन कल्पतां पृष्ठं यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां
स्तोमश्च जजूचौ ऋक्षां च व्यतरसन्तरं च स्वरदेवा अगनमामृता अभूम प्रजापतेः प्रजा अभूम बीट स्वाहा स्तोमश्चौ जजूचौ ऋक्षां च व्यतरसन्तरं च स्वरदेवागनमामृता अभूम प्रजापतेः प्रजा अभूम बीट स्वाहा। हरे ओम।